कालीतारमहाविद्यां षोडशीं भुवनेश्वरीं भैरवीं छिन्नमत्सा च विधां तु मावधिं ततां बगलां सिद्धविद्यां च मातङ्गीं कमलात्मिकां एतद्दशमहाविद्यां सिद्धविद्यां प्रकीर्तिदां कालितारमहाविद्यां षोडशीं भुवनेश्वरीं भैरवीं छिन्नमत्सा च विधां तुमावधिं तता बगलां सिद्धविद्यां च मातङ्गीं कमलात्मिकां एतद्दशमहाविद्यां सिद्धविद्यां प्रकीर्तितां कालितारमहाविद्यां षोडशीं भुवनेश्वरीं भैरवीं चिन्नमत्स च विद्यां धूमावदीं तदां बगलां सिद्धविद्यां च मातङ्कीं कमलात्मिकाम् एतद्दशमहाविद्यां सिद्धविद्यां प्रकीर्तिता गुरुर्ब्रह्म गुरोर्ब्रह्म गुरोर्विष्णुगुरुर्धेवो महेश्वर परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्यज्ञानाञ्जनशालज्ञां चक्षुरुन्मीलितं येन तस्मै श्रीघुरवे नमः अकण्ठमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीखरवे नमः ब्रह्मनाधं परमसु सुखदं केवलं ज्ञानमूर्तिं ददान् ददातिदिं गगानासदर्श्यां तत्त्वा मयाधिलक्ष्यम् एकं नित्यं विमलात्मदलं सर्वाधिसाक्षिमद्भुवद्बाथीतं त्रिगुणारहितं सद्गुरुं तं नमामि गुरोर्ब्रह्म गुरोर्विष्णुगुरुर्धैवो महेश्वर गुरुस्साक्षात्परब्रह्म तस्मै श्री गुरवे नमः ॐ यद्गृहां परं लोके सर्वरक्षकरं नृणां यत्र कस्याचिदाख्यातं नन्मो ब्रूहि पितामहः अस्ति गृहतां विप्र सर्वभूतोपकारखं दिव्यास्तुं कवचं पुण्यं तच्चरुणुवां महामुने प्रथमं शैलपुत्रीं च द्वितीयं ब्रह्मचारिणीं तृतीयं चन्द्रघण्ठाधिं कुष्माण्डेधिं चतुष्कर्तकं पञ्चमं सकन्धमाथें षष्ठं कात्यायनीं च सप्तघं कालरात्रेधिं महाघौरेदीं चाष्टमं नवमं सिद्धधात्रीं च नवा दुर्घां प्रकीर्तितां उक्ता ये दीनिं नमानीं ब्रह्माणिं महात्मनां आघ्न्नां ब्रह्म महामुदं शत्रुमध्ये गदाणे विषं मे दुर्गमे चैव भवात्यं शरणं गदा न तेषान् आं जायते किं च दुर्भां रणसङ्कटे न पादं तस्य पश्यामीं शोकदुःखभवामिहिं यन्तुं वक्तयां स्मृधा ननुं तेषां वृद्धिं प्रजायते ये से तं सन्त सं संशय प्रेता संस्ता चामुा वराही महिषाससन ऐद्री जग सारूढ़ा वैष्णवी गरुासन मह महेश्वरी वृषारूढ़ कौम लक्ष्मी लक्ष्मीपदंसना देवी पदस्ता हरप्रििया हरिप्रिया रुपदराँ देवी ईश्वरी वृषवाहनब्रामीहंसमारूढा सर्वाभरणभूषिताम् इत्यन्तां मातरं सर्वयोगसमान्विथ नानाभरणशोभाज्ञां नाना रत्नो भषोभिध दुष् रथामारूढां देव्यां क्रोधसमा समाकुल शृङ्गं चक्रं गदां शक्तिं हलं च मुसलायुधं गेडघं तोमरं चैवं परशुं पर पशावे चुंधा त्रिशूल चम शंखमायुधमोत्तम हुदनाम भक्ता धरा युधा देवना चिताये नमस्ते स्तु महारौद्रे महाधोर पर्मे महाभले महास्नु महाभया विनाशिनी मा दी दुष्टअक्षे शत्रुना भय विद्रय प्राच्यां रक्षदो ममैन्द्रीं अग्ने अग्न्यामित्रा मित्रादेवतां दक्षिणो वा युम्बराहि नेत्रत्यां गड्घारिणीं प्रतीच्यां वारुणीं रक्षेन्द्रां वयध्यां मृगवाहिन्यम् उदेच्यां पातुं खौमा रें एषा ज्ञां शूलधारिणीं कुर्दब्रह्मणै मे रक्षधा अस्तुं वैष्णवीं तथा एवं दशा ओ रक्षो छामुण्ठा स्वा स्वाहना स्वा जय मे चाग्रहं पातुं विजया पातुं प्रतिष्ठा अजित्थां वामपा देन्तुं दक्षिणे चापहा चापराजिदा शिखामुदोथिनीं रक्षमा मूर्धनं व्यवस्थितां मूलाधारं ललाढे च ब्रह्मै रक्षदौ यशा ये, यशस्विने त्रिनेत्रा च ब्रह्मै मध्यां यमाधण्डश्च नासिखे शाङ्खनीं चक्षुस्मोदे त्रय श्रया श्रयोधरा वासिनी कापालौ कालिकां रक्षेत् कुर्मलौ तुं शाङ्करीं नासिका यं सुगन्धां चं उत्तरेष्टां च चर्चिका अदरे चामृताकलां जिप्रायां च सरस्वतीं धनन्तस्तं रक्षतु कौमारीं कष्टदे चण्डिका जडाण्डिकां त्रितडां च महामाया च तु तलुखे कमाक्षीं च बुङ्घां रक्षेत्वाचं मे सर्वमण्डला ग्रीवायां ब्रह्मखालिं च पुष्ठांसें धनुर्धरीं नीलग्रीवा ब्राहिं कण्डे नलिखां नालकुम्भरीं स्कन्ध एं गड्गागिनीं रक्षे दूं ब्राहुमे वज्रधारिणीं हस्तयोधारिणीं रक्ष दंबिघा चांडागुलेश नगाचोलेश्वरी रक्षोधुस्ते रक्षोधु किलेश्वरी सैन्यारक्षण महादेवी मन शोक विनाशिनी हृदय ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्ष गृहा गृहेश्वरी तदा पद भूतानां कामिकां मूढ़े गृहे महिष महिषवाहिनी काण्डयां भगवतीं रक्ष जानुनीं विज्ञानवासिनीं जण्डे महाबला रक्षन् सर्वकामग्रप्रदायिनी गुल्फयो निसिंहीं चं पदपृष्ठे तु तैजसि पदाजाङ्गुलिशं श्रीं रक्षे पादाधरास्थलावासिनी नखानं द्रंष्टकारालें च केशासवैलोकाश्रिणीं रोमकुभेशं कौभेरीं स्तुता वाघीश्वरीं तदा रक्तमज्जावसासं सृदयदासीं पर्वते अनन्तरं कलारात्रिश्च प्रीतं मुकुटेश्वरीं पञ्चवदे पञ्चोकर्षं कफें चूडामणिगस्तां ज्वालामुखीं नगाज्वालमयथां सर्वस शुक्रं राहिणीं सें रक्षोजन्यं चत्रैश्वरीं तदा अहङ्कारं मनोबुद्धिरक्षे में धर्मधारिणीं प्रणा प्राणापानौ तदा व्यानास्तुदां च समाखानं ब्रह्महस्तां च मे रक्षोत्मनां कल्याणस्तुभ रसे रोभे च गन्धे च शब्दे स्पर्शे च योगिनि सत्वं रजास्तं मे रक्ष सदा आयुं रक्षत्व राहिं धर्म रक्षतु वैष्णवीं यशाकीर्तिश्चलामोर्धनावन्धिं चक्रिणि गोत्रमिन्द्राणि मे रक्षन्माहुं रक्षचण्डिके उत्तरानुम्रक्षण महा लक्ष्मीर भैरव रक्षधंभार अभिम पनस्ता नाम, नाम रक्षे नार्गम क्रेमकरिम तदा राजधारे महा लक्ष्मीर जयांशर्बधम स्थिता रक्षा हीनम तुम स्तायंतां वर्जिदम कवचेना तो तत्सर वम रक्षा मेधीव जयंथिं बाबनाश निम नाम कच्छेन तुम यदि स्चर जो भवात कवचेनावृतिं नित्यं यन्त्रयन्त्रेव गच्छति तत्र तत्राक्षलभदञ्चजयं सर्वकालिमि यं यं चिन्तयते कामं तं तं प्रमक्तिं निश्चितां परमश्चर्याणां परमात्मने भूतले पुमान् निभये जयधे मर्त्यसङ्क्रममेष्टपरिज त्रैलोक्ये तुं भुवे भुज्यं कवचे नावृतं पुमान् इदं तुं देव्या कवचं धेव्या नापभि या प्र या पदे ये नित्यं त्रिसन्ध्यां त्रिद्ध्या वान्ति दैवे कला भक्त्यस्य त्रिलोकस्योष्टपरिजात जैवेथुं कर्षस्तं संग्रहामापृत्य विवर्धिता नायन्ते व्यायन्तां सर्वे लूता विस्फोटभोटगदया स्थावरं जङ्घमं चैवं कृत्रमं छापीं यदक्षिम अभिचारिणीं सर्वाणि मन्त्रयन्त्राणिं भूतले भूचुरां घेचरा शैवं ज्वलज्ज्वलरे पधोषिका सहजाकुलकुलजामाला डाक्किनी शाकिनी तदा अन्तरिक्षचरा धोरा डाक्किनीस्त्य महाबला ग्रहभूदपिशा राक्षस ब्रह्मरक्षस व्यथालां कुष्माण्डो भैरवाद नाशयात्रीं दर्शधात्यस्यं खवचे हृदि संस्थिते मन्त्रो न सर्वं यज्ञराजस्थोजयवृद्धिघार्परं यशस्सावर्धितं स्तोपिं कीर्तिमण्ठिदा बुथले जबे तत्स्वानिं छण्डिं कृत्वां तुं खवचस्तपुरा यवधामण्ढलं दे त्वां सथैलावनखामननं ततवष्टे भीं महेन्द्रियं संस्तं पुत्र पौत्रातिः देहदां परं स्थानं यस्तु ऐं दुर्लभं प्राप्नोतिं पुरुष नित्यं महामाय प्रसन्नता लभेत् परं रूपं शिवेन सह मोदेत् ॐ इति धेव्या कवचं सम्पूर्णं मध्ये सुधाधिं मणिमण्डलपर परन्थवेधां सिंहासनोपराधां परि पीथावर्णां विभूषिताङ्गिदेवी भर नमामि नमामिं दृधामुण्ढगौराजिह्वां जिह्वाग्रमध्यां करेणं देवीं वामेन शत्रून् परिबीढया निीं च चन्दक्षिणेनं पीताम्बराधयां द्विभुजां नमामिं त्रिशूलधारिण्याम्भां सौव सर्वसौभाग्यधायिनीं सर्व

त्रिनेत्रां चं कमलासनासंस्थितां मुद्घरां दक्षिणे पाशां वामे जुह्रां वज्रघं पीताम्बरां सान्ध्रान्दाडमनिभयोधरां हेमकुण्डलभूषणां छं पीता चन्द्रदर्शस्ते घरां पीतभूषाणां पीडाङ्गीं सर्वसिंह सिंहासने स्थितां एवं द्यत्वां जपेत् स्तोत्र मेख्राग्रकथा मानस सर्वसि सर्वसिद्धप्नौतिं मन्त्र ध्यानेत् ध्यानेत्पुरं सरन् अराध्यां जगदम्बां दिव्यघवें रमाजिकौ स्तौ तुभ्यं मौति चन्द्रनुकण्ठभे परिमालस्तम्याढां ननसिं संस्थानुद्रहे सौभाग्यो ब्रभाते श्रीमुद्गमाघले प्रसिद्धं विमले दुःखपलें पाहि माम अनन्धकारिणीं देवीं रिपौ स्तम्भनकारिणीं मधनोत्मादिनीं चैव प्रतिष्ठानमघनकारिणीं महाविद्यां महामायां स धस्त्यां फलफलप्रधां यस्यां स्मरणमात्रैणां लोकत्रयं स्तम्भनेयं क्षणात् वामे पश्चाढां कुशौस्तकां तस्याधरणाथं वरं शुभं दक्षिणे क्रमथे वज्रं गता दीह्भयानीं च विव्रधीं संस्तस्रोत् अयं पीता माल्यानुमोत्तमान् पीताम्बरां देवीं ब्रह्मा हि सुरा सुरवन्धिनां के केयूराङ्घकुण् कुण्डलभूषां बगलां दुर् दुरिधां ज्वलब्धेवं तरुण आधिष्ठिया में दाम खाऊं यांस कल कल्प दुमा लाने ही निरासम स्त्रां प्रपो के स्तंचिंथायोला सदा लड़ा था तम पंचोतरे एवं विधाम धम बगलाम ध्यातवाम मनसेम साधका सर्वसंपद समुदार तम स्तोत्र चा चालथं खनखं कुण्ठलौ लस्तिं चारुं खण्डस्तरां लसतं खनखं च मण्ठधारुदिकं च विभिन्नात्मकं गदाहस्तविभाक्षतां कालि कलिता तैलोजिदां चरां स्मरामिं बगलामुखीं विमुखावढामुखस्त्वं विनि पेयुशोधादिमध्ये चारुविलस्सधरुणरत्नज्वले मण्ठले मण्डवे

मनोज मनोज्ञरां पेथाध्यानपरोधयं कुम्भकुम्भकवाशाद् बिभ्र बीजं बीजं स्मरेत् पार्थिवं नस्य मित्रमुखस्यां वाचिं हृदये जटायं भवेत् तत्क्षणात् मन्त्रस्थं फलं विवक्षा धलनें स्तोत्रं पवित्रं च ते यन्त्रं वाहिनियान्त्रेण त्रिक् त्रिजगधद जैत्रे नीत मातत्रिभाघलनाम ललिता जंधोमूर्घ तस्में संसद मुखस्तंभ भवेदीना वादे मुखेदी रतांगी रक्थां, क्षेत्रपत्रे वैशानाराम श्रीथा क्रोधीम श्यामपथीं दुर्गजनं सुझन्थीं क्षिप्रानुघां गञ्चति गर्वधीघ गर्वे गर्वधी सर्वविच्छाजडिथे त्वधा यन्त्राणा यन्त्रित श्रीनये बगला मुखीं प्रतिधानं कल्याणीं तुभ्यं नमः दुष्टस्तम्भनामुग्रविधा शामनं दरिद्राविद्रावनां भूभ्रं संस्तनं छं यन् मुन्त्रां चेतस्समाकृषणां सौभाग्ये गानिदां समदुष्टां करुणा यभोर्वक्षेणं शास्त्रो मरीणामविस्तुं पूरतो मारतास्पधियं वपु माधार्भिजयं मधविधा विवक्षवधान् जिह्वां चं सङ्कीलयां ब्राह्मीं यन्त्रयं मुद्रया शुं देश देशनामुग्रां जितां स्तम्भय शत्रो शत्रोष शत, चोतुत्रयां चूर्णयां शुंघयदां घौराङ्गीं पितां भरै विधातां बगलां बघलें हरं प्रणनां करुणायुवर् प्रेक्षणे माता भैरवीं भद्रकालीं विजये वराहीं विश्वाश्रये श्रीविधे समये महेशीं बकले कामेशीं वामे रमे मातङ्गीं त्रिपुरे परमात्परे सर्वगर्वर्घवदे देसोऽहं दसोऽहं शरणागतास्मिं कृपयां विश्ववेश्वत्रिहं मम विश्वविश्वत्रिहम तद्वविधां परं त्रिलोकाजननीं विद्या दाविधासिनीं योक्षाकर्षणकरिणीं त्रिजगधा दुष्टो दुष्टोच्छालनकारिणीं पशुमनं सोमहंस हंसधायिनी जिह्वां कीलया वै वैरिणां विजयस्ते ब्रह्मास्त्रविद्यापरा माता श्रूयतुं मनोरमं सद्यां दिव्यां पठेत् सदा रमं धृत्वां यन्त्रमिधं तस्य समरे ब्राहे करे वघले राजो नें वरा योषे धां खालीं सर्प मृगेन्द्रां कलस्थे वैश्दान्तीं विमोहिता रिपुघणां लक्ष्मीं सर्वधा सर्वथा अनुधीमास्तां साधकों यच्छीखलां पठेत् भुवने पूजयते दिव देवावर्घ सकलमालाकृत्यां दत्वा दृष्टां चं लोके भवेथिं परं परमसिद्धां लोकमातां परम्भां पवे पीथवस्त्रावासनामि निवेशिता देहं पुल्लापुष्परविमविलोचनानरम्यं देव्या जगाधानज्ज्वलाम्भूषं पर्य पर्यगणोपरिं लसधादिभूतां वां कुम्भ होम हेमा नथगुण्ढलोकलोलां वैरि वैरिनिर्धला कारणा शोभां चिन्तायामिं बगलां हृदया हृदयाब्जे चिन्तायामिं शुभाजां ऋणिहस्तां शधाभोजां चं सुरवन्धिदाचारुणां भीम परिवृतां बगलां बगलाम्बालां चैरान् आं सकडां चं प्रहरनासमये बन्धेयं वरि मध्ये वारिमध्ये ब्राहिवादे विवादे प्रकृ प्रकोपिधनुप्ररे दिव्याकालेम्नाश्रयामं वाश्रये वा स्तम्भने वा रिपुवधना समयदे प्राणावधेरणे वा गच्छ स्तिष्ठ श्रीखलां स्तपवमिदां करये पितालक्ष्मीं सर्वसौभाग्यमायुं पुत्रा सम्पदं राज्यमिष्टं च सिद्धं मातश्रेये सर्ववशायन्त्रीं प्राप्तं सर्वभूतैलेतास्परे गृहे नासिकं गर्वें प्रणमामीं श्रीसं गमें मोक्षदीं द्रोषीं मित्रार्थीं पातकं सुकृतिं क्षमा वल्लभो मृत्युवैधिं दूषण आं घृणातिं वें यत्पथा संसेवनात् त्वं वन्दे भवविधा व्यञ्जनकारीं गौरीं गिरीशाप्रियां मृत्यु वैधी दृढां घृणां वें स्थाप संव्यं त्वं वन्दे भवविधा गौरीं गिरीशप्रियां

स्मते त्वं बगलामुखे सिद्रां सद्यो भास्तुं गुरुवरा गुरोभक्त्या नाम नेव्यं यस्य कस्यचित् पितां भरां चिमुदां त्रिने त्रिनेत्रां ग्रथासं झोलां शिलामूर्घस्थां च समेस्तं बगलामुखे सिद्धां सम ये वास्तम घुरो वाजम वाह्या विशास्तम योगोध्या वाजाम संस्थाम पंच संस्थाम बरो यस्ताम तरा तरा गायत्री बार प्रताम हरा हरि हरा मना नेम तत्पानाम नारायणम प्रदात्मया कालेम स्तवाकंदम कार्य सिद्धत प्रदायम जिम स्ट्रीम रुद्रमालायम उत्तराखंडेम श्री बगलास्तोत्र महा विद्याम बगला मुगेस्तोत्रम ब्रह्माष्टरूपिणीदेवीमातां श्रीभगलामुखीं सुदक्तारूपां च ब्रह्मानन्दप्रदायिनीं महाविद्यां महालक्ष्मीं श्रीमत्पुरसुन्धरीं भुवनेश्रीं जगन्मातां पार्वतीं सर्वमङ्कलां ललितां भारवीं शान्ताम् अन्नपूर्णां कुलेश्वरीं वराहिजन्नमत्स च तारां कालीं सरस्वतीं जगत्पूज्यां महामायां कामेश्रीं भगमालिनीं दक्षपुत्रीं शिवागस्ता शिवरूप शिवप्रियासंपत्की सर्वोक वशंक वेद विद्या महापूज्य भक्तोषी भयंकरीम स्तंभन रूप स्तंभिनी चंदुष्टस्तंभनकारिणी भक्त प्रिया महाभोगा श्रीव्या ललितांबि मनोपुत्री शिवानंदम आतंकी भुवनेश्वरी नारिंह नरेन्द्र चपाराध्या नरोत्थमा नागिनी नागपुत्री चम नागराज सुधा उमा पीतां भाम पीत पुष्पां चम पीत वस्त्र प्रियां शुभां पीत ग्रंथ प्रियां शुभां अर्ध देवीं गधा मुद्गरधारिणीं सावित्रीं शुद्धां सदोधार अभिवर्धिने विष्णुभां जगत्मा ब्रह्म हरिप्रिया रुद्ररू रुद्रशक्तिम ईं भक्तवत्सलाोकमाता शिवां सन्ध्यां शिवपूजत् धनाध्यक्षिच धर्मदाधन धाधना धना चंडदर्पहारी देवी शुंभासुरवाहनी राज्यरी महिषा महिषासुरमर्दने मधुखड़ महंत्री चं रक्तबीजा विनाशिनी दुम्राक्षद्रीम चम भंडसुरा विनानानानानानानानानानाशिनी रेणुपुत्री महाम भ्रमरी भ्रमरांबिगा ज्वाला मुखी वज्रकाी बगलां शत्रुनाशिनीं इंद्राणी इंद्रपूज्य चम गृहमाता घुणेशरी वज्रपालशरां धेवीं जिह्वा नामनाम भक्तानंदगरी बगलां परमेशरीम फरम, अष्टोत्तरश नकलायाथ्यपलेपो बाधा विनर्मुता लक्ष्मीस्थरियावाप्नुया भूतप्रेतविशास्थं ग्रहपीठानिवारणं राजानें वशामद्यं सर्ववर्णं च विवर्धें ननाविधं च लभते राज्यं प्राप्नोतिं निश्चितं भुक्तिमुक्ति मावाप्नोतिं राक्षसं शिवासनं भवेत् इतिं रुद्रात्मालिं ब बगलाष्टोत्तरसनामं स्तोत्रं नमो महाविद्यां वरदां बघमालिनीं दयालां रक्षस् स्त स्तम्भनक्षणमे करं सुमेत हरे कुलकालां नमो नमो पीथाम्बरां भगवदीं भगलां गीं नमो कल्याणीं भक्तवत्सलां शत्रुनाश्नीं नमो महाविद्यां वरधानीं अमृतसागरभेचतुम्हारां रत्नजडिदमणिमण्ठितप्यारां सर्वसिंहासनपर असेना पीथाम्बर अतिधिव्यनविना सर्वभोषाणसुन्दरधारें शिरपरचन्द्रमुकुटशृंहारें तीर्नेत्रद्वभुजमृणाला धरे मुद्गारपाशकराला भैरव करे सदाव काय सिद्धि खाम सब विदन दसाय तुम हताशा का निपट सहारा करे अकीचन हरि धारा तुम तारा भुवनेशी त्रिपुर भैरवी वेश्री चिन्ह भाला धूम आतंकीं गायत्रीम तुम बगलाम रंगीं सकल शक्तोंो तुम मे साजे ह्म बीज मे भीच विराजे कीलन हरिकुलन वशीकरण वशीकोहन दुष्टोच्चारण कारक माता हरिजुहरा कालक सदाता साधक के विपति की त्राता नमो महामाया प्रख्या मुद्दार शिला अति भरी प्रथा सन पर किए सवारी तीन लोक दस दिशा भवानी विचारथ तुम जन इतकल्याणि हरिअरिष्टरोन खो बुद्धिनाश करन को हाथ पा हो तब ताके अनहो जीव बीच मुद्दार भाके चोरों का जब संकट आवे रण में रिपुम से धीर जावे अनल अनिल विप्लव धाराव वाद विवाद भावे मूड आदि अभिचारण राज संकट राजभीति आपत्ति सनकर ध्यान करता सब कष्ट समारोह भूत प्रेतने बाधा आवे तुमेरा राजबंध जावे सभा भेच स्तंभन जावे नाग सर्प वृक्षिखाति भयंकर कलहा सब सत्वर रोग की नाशन हि हरी पुरुष राज समोहक नमो नमो पीतांबरा सोहक तुमको मनावे श्री समृद्धि सुयशन शक्ति शक्तिशर्य की तुम हि विदाता विनाश माता ऐश ऐश्वर्य सिद्धिदाता शत्रुनाशिनी विजय प्रदाता पीतांबरा नमो कल्याणी नमो पात बगला माता, महारानी जो तुम के तुम लेताई योग क्षेम से करो सताई आपत्ति जन की तुरंत निवार आदि व्यादि संकट दर खारो पूजा विधि नहीं जानतेरी अर्थ न आकर कर हो तेरा मेघपुत्र आती निस्तल उपाय हाथ जोड़ शरणागत आया जग में नमो मह, महा महादेवी हे माता पीताम्बरा नमो सुखदाता सौर रूप घर बंती माता सुख समि सुयश की धाता सुख सु हमारा सुख संपत्ति सुरेश की धाता रौद्र रूप